श्रीगुरुभ्यो नमः। वन्दे वाणी विनायकौ। सर्वेभ्यः अपि प्रणामः। संस्कृतभारत्याः गृहे गृहे रामायणम् इत्यस्मिन् उपक्रमे प्रतिवर्षं रामायणस्य पारायणं प्रवर्तते। ऐषमः रामायणपारायणे सर्वेपि सुन्दरकाण्डे अचिरात् प्रविशन्ति। अद्य सुन्दरकाण्डस्य पारायणं भविष्यति। सर्वेभ्यः अस्मिन् शुभे दिने, अस्मिन् सुप्रभातसमये काण्डस्य आरम्भाय शुभाशयान् वयं विचिनुमः। विशेषतः सुन्दरकाण्डं नाम पूर्णतः हनुमतः भगवतः लीलाविलासः सुन्दरकाण्डम् इति वक्तुं शक्यम्। यद्यपि श्रीरामचन्द्रः रामायणस्य नायकः, रामकथायाः साक्षात् प्रभुः नायकः, सर्वात्मना रामः एव, परन्तु सुन्दरकाण्डस्य लीलापुरुषस्तु अवश्यं हनुमान् इति अस्माभिः सर्वैः अपि परम्परा तः ज्ञायते एव। हनुमतः वैशिष्ट्यं सुन्दरकाण्डे कथम्, अस्माभिः सुन्दरकाण्डं कथं पठनीयम् इति चेत् एवं तत्र अस्ति। प्रथमतः प्रायः 15 सर्गपर्यन्तं सर्वात्मना सीतायाः अन्वेषणं, लङ्कायां सीतायाः अन्वेषणं, समुद्रोल्लङ्घनं, पुनः अत्र अशोकवाटिकायां प्रवेशः, तावत्पर्यन्तं सर्वानपि स्थानविशेषान् हनुमान् तत्र विचिनोति। सीतायाः दर्शनं न जातं। पुनः अन्ते 14 सर्गात् परं 15 सर्गे मातुः सीतायाः दर्शनं भवति। तत्र हनुमान् सीतां कथम् अन्विष्टवान् इति सूक्ष्मता यदि ज्ञातव्या, एकं वाक्यं तत्र प्रयुज्यते वाल्मीकिना, चतुरङ्गुलमात्रोऽपि नावशेषस्य विद्यते इति। नाम सम्पूर्णभूमण्डले कपिभिः सीतायाः अन्वेषणं तथा सूक्ष्मतया कृतं, चतुरङ्गुलमात्रमपि स्थानं ते न अत्याक्षुः, तावत् तैः सूक्ष्मं गभीरतया सीतायाः अन्वेषणं कृतं। लङ्कायामपि हनुमता तथैव अन्वेषणं कृतं। लङ्काप्रवेशकाले अत्यन्तं विशेषतः तत्र प्रयोगः अस्ति, चक्रेथ वामं पादं च इति। तन्नाम शत्रुस्थानं यदा प्रविश्यते तदा अवश्यं वामपादः तत्र निवेशनीयः इत्येव तत्र सः सिद्धान्तं मन्वानः तथा प्रविवेश। समुद्रोल्लङ्घनं तत्र अत्यन्तं लीलाविलासाः अस्माभिः ज्ञाताः एव। तत्र हनुमतः वैभवं, बुद्धिवैभवं, पराक्रमवैभवं तत्र अस्माभिः गवेषणीयं, विज्ञातव्यं च वर्तते। चतुरोपायः इति अस्माभिः उच्यते खलु, सामदानभेददण्डाः। ते उपायाः हनुमज्जीवने कथं विलसन्ति। अणिमा महिमा चैव गरिमा लघिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः इति वदामः। तादृशसिद्धयः हनुमज्जीवने कथं विलोक्यन्ते इत्यादिकम् अनुक्षणं यदा सः इच्छति तदा स्वदेहस्य गुरुत्वं सम्पादयति, तदा सः स्वदेहस्य लघुत्वं सम्पादयति, सः देहस्य महत्त्वं सम्पादयति। बहुधा शक्तिः तेन आसादिता। तेन तादृशं तपोमयं जीवनं विहितमिति हेतोः एतत् सर्वं तस्य सुलभम् अभूत्। इतोपि विशेषः एतदर्थमस्ति, तन्नाम हनुमतः सुन्दरकाण्डे दशसर्गं विशेषाः भवन्ति। प्रथमं दशसु तेन पूर्णतः सीतायाः अन्वेषणं क्रियते। अनन्तरं लङ्कायाम् अन्यविधविचाराः तत्र प्रवर्त्यन्ते। रावणागमनपर्यन्तम् अन्यविधविचाराः, सीतायाः कष्टस्य किं कष्टकोटिपरम्परा इति ज्ञातव्या 21 सर्गतः पुनः 30तमसर्गपर्यन्तं। नाम तथा तस्याः कष्टस्थितिरासीत्। स्ववेण्या एव उद्बन्धनं कर्तुमपि सीता प्रवृत्ता आसीत्। अनन्तरं प्रायः 30 अथवा 31 सर्गतः आरभ्य 40 सर्गपर्यन्तं पूर्णतः हनुमता सीतया सह कृतः संवादः यः वर्तते सः सर्गः वर्तते। अनन्तरं एतावत्पर्यन्तं किञ्चिदिव बुद्धिविलासः, बुद्धिवैभवं हनुमतः। इदानीं पराक्रमवैभवम् 41 सर्गतः 40 सर्गतः 50 सर्गपर्यन्तं तत्र अशोकवनभञ्जनं, प्रस्थपुत्रादीनां भञ्जनं, सेनापतीनां भञ्जनम्, एवमेव अक्षकुमारस्य सम्मर्दनं, ततः अग्रे तत्र इन्द्रजितः ब्रह्मास्त्रेण स्वयम् आत्मानं सः तत्र बद्ध्वा रावणस्य पुरस्तात् उपस्थापयते। एवं बहवः अंशाः तत्र विज्ञायन्ते। तदनन्तरमपि तस्य तत्र रावणसभायां सम्भाषणं, तत्र रावणस्य विलोकनं, एवमेव तदनन्तरं सुग्रीवादिभिः सह संवादः नाम रावणसभायां सम्भाषणकाले दूतवधः न कर्तव्यः इति उच्यते। सुग्रीवः तदा एव रावणं धर्मं
निर्दिश्य सः हनुमतः साहाय्यं विदधाति। एतादृशाः अंशाः पुनः तत्र सम्पूर्णलङ्कायाः भञ्जनमिति स्यात्। एतादृशाः बहवः अंशाः तत्र विलोक्यन्ते इति सुन्दरकाण्डस्य विशेषः। अन्ते च मातुः सीतायाः इति चूडामणिभूषणं समादाय रामाय प्रदर्शयति, रामाय प्रददाति च। तस्मिन् काले रामस्य हृदये आनन्दः जागर्ति। एतत् सर्वमपि हनुमता स्वयं साधितं। प्रथमसर्गे समुद्रोल्लङ्घनतः अन्ते रामशोकपरिहारपर्यन्तं, सीतायाः मनसः शोकपरिहारपर्यन्तं सर्वः अपि लीलाविशेषः हनुमता साधितः इति अत्र विचारः, विशेषोऽपि। किञ्च सुन्दरकाण्डस्य इतोपि वैशिष्ट्यं नाम सर्वाणि अपि महत्त्वपूर्णपात्राणि रामायणस्य अत्र समायान्ति। रावणः अत्र समागतः, विभीषणोऽपि समायाति, रामलक्ष्मणौ अत्र समायातः, सुग्रीवः समायाति, अनन्तरं हनुमतः लीलाविलासः स्वयमेव वर्तते। जाम्बवदादिकपिमुख्यानां सम्भाषणानि दृश्यन्ते, राक्षसमुख्यानां सम्भाषणानि कानिचित् रावणसभायां परिशील्यन्ते। एवं बहूनाम् अत्र सम्भाषणानि दृश्यन्ते। किञ्च हनुमतः तत्र पञ्चभूत समं पराक्रमम् अपि वयमत्र द्रष्टुं शक्नुमः। एवम् अत्र विलासः। इतोपि वैशिष्ट्यं नाम हनुमतः इदं वैशिष्ट्यं, रावणसभायां यदा सः रावणं द्रक्ष्यति तदा रावणस्य निर्णयं सः केन आधारेण करोति, किञ्च श्रीरामचन्द्रस्य निर्णयं सः केन आधारेण करोति। श्रीरामचन्द्रस्य परिचयं सर्वदापि हनुमान् एवमेव करोति। रक्षिता स्वस्य धर्मस्य, स्वजनस्य च रक्षितः, वेदवेदाङ्गतत्त्वज्ञः, धनुर्वेदेश निष्ठितः इत्येवं सः धर्मस्य आधारेण रामस्य उपस्थापनं विदधाति सर्वत्रापि। तथैव हनुमता रामस्य परिचयः कृतः। परन्तु रावणस्य सभायां रावणस्य पुरस्तात् रावणं सः परिशीलयन् आत्मनः निर्णयं तत्र मनसि आकलयति। सः तत्र धर्मेणैव रावणस्य तत्र विवेचनं करोति। तत्र अहो रूपम्, अहो धैर्यम्, अहो सत्त्वम्, अहो द्युतिः, अहो राक्षसराजस्य सर्वलक्षणयुक्तता, यद्यहं तत्र स्यादयम् असुरलोकस्य सशक्रस्यापि रक्षिता, यद्यधर्मो बलवान् स्यादयं राक्षसेश्वरः इत्येवं तत्र कथनमस्ति। अधर्मः यदि न बलवान्, एतस्मिन् धर्मः यदि अभविष्यत्, अवश्यं एषः शक्रस्यापि रक्षिता भविष्यत् इति। परन्तु अधर्मतः एषः तत्र नीचः रावणः जातः इति अत्र अंशः विज्ञायते। एवमेव इतोपि कश्चन महत्त्वपूर्णः अंशः नाम लक्ष्मणस्य निर्णयः सीतया श्राव्यते। सः अपि महत्त्वपूर्णः अंशः। तन्नाम अयोध्याकाण्डे उच्यते खलु, तत्र सुमित्रया उच्यते वनगमनकाले, किमित्युक्ते रामं दशरथं विद्धि मां विद्धि जनकात्मजाम्, अयोध्यामटवीं विद्धि गच्छ तात यथा सुखम् इत्युच्यते। इत्युक्ते रामः एव दशरथः, अहमेव सीता, एवमेव सीतायामेव अहं द्रष्टव्या, एवमेव वनमेव अयोध्या, एतदेव भवतः जीवन धर्मः, एवमेव भवता जीवितव्यम् इति सुमित्रया आदिश्यते। तथैव लक्ष्मणेन जीवितं वा? तेन तथैव जीवितम्। इदं केन प्रमाणीक्रियते चेदुत्तमम्? अवश्यम् इदं सीतया प्रमाणीक्रियते चेदुत्तमम्। सीतया कदा प्रमाणीक्रियते? सीतया तत्र सुन्दरकाण्डे प्रायः 35 सर्गे इदं प्रमाणीक्रियते हनुमता सह सम्भाषणकाले। पितृवद्वर्तते रामे मातृवन्मां समाचरन् इति शब्दः तया प्रयुक्तः। तन्नाम रामं दशरथं विद्धि, पितृवद्वर्तते रामे, मातृवन्मां समाचरन् तत्र मां विद्धि जनकात्मजाम् इति प्रयोगः अस्ति। एतादृशं तत्र वैशिष्ट्यम् अत्र विज्ञायते। एतादृशाः बहवः अंशाः सन्ति। किञ्च सूक्ष्मतया कस्यचित् कार्यविशेषस्य नितरां दर्शनानन्तरं कार्यम् आरम्भणीयम् इत्यपि तत्त्वम् अत्र ज्ञायते। प्रथमसर्गतः 15 प्रायः तावत् सर्गपर्यन्तं सर्वत्रापि पश्यति, एवमेव क्रियापदानि तत्र दृश्यन्ते। पूर्णतः विलोकनम् अवलोकनं तदेव तेन हनुमता कृतं। तत्रैव तेन विशेषतः योजना कृता। एवमेव प्रतिनायकस्य गुणस्वभावः रामपक्षीयेण हनुमता अत्रैव विज्ञाताः आसन्। एवम् अन्ततो गत्वा जीवानेव मोक्तुं प्रवृत्तायाः सीतायाः आशाबन्धं प्रदाय, किञ्च इतः परं त्वया न शङ्कनीयम्, अवश्यं रामलक्ष्मणौ जीवमानौ स्तः, तयोः योगक्षेमः सम्यगेव प्रवर्तमानः अस्ति, त्वया
आत्मा सम्यक् रक्ष्यते चेत् तयोरपि तत्र श्रेयः लप्स्यते, अचिरात् सङ्गमः जायते। एवं बहुधा अंशान् सः तत्र निरूपयति। अन्ततो गत्वा डिप्लोमसि मध्ये कथं भाषणीयं, कथं तत्र निरूपणीयम्, एतादृशाः बहवः अंशाः यदि ज्ञातव्याः, हनुमतः डिप्लोमेटिक् नेचर् अवश्यं अत्र विज्ञायते। अतः सुन्दरकाण्डम् एकं सुविलक्षणं तत्र स्थानम् आवहति रामायणे। रामायणे सुन्दरकाण्डस्यैव अन्यतरसाधारणवैशिष्ट्यानि। अत्यन्तं दुःखितस्य श्रीरामचन्द्रस्य, अत्यन्तं दुःखितायाः सीतायाः काण्डं नाम सुन्दरकाण्डं। तत्र तत्कर्ता हनुमानेव। अतः तयोः अत्यन्तं विदूरं गतयोः रामसीतयोः योजनकार्यं सुन्दरकाण्डे कृतम्। एतादृशं हनुमतः लीलाविलासं कार्यस्य विलोक्य तत्र श्रीरामचन्द्रः साक्षात् तम् आलिङ्गति। वस्तुतः समग्रसुन्दरकाण्डस्य परमसौन्दर्यं, स्वारस्यं कुत्र इत्युक्ते युद्धकाण्डस्य प्रथमे सर्गे विज्ञायते। युद्धकाण्डस्य 14 श्लोके प्रथमे सर्गे तत्र "न कुर्मि सदृशप्रियम्" इत्युक्त्वा "रामस्तं परिषश्वजे" इति प्रयोगः तत्र क्रियते वाल्मीकिना। रामः अत्यन्तं प्रीत्या सुन्दरकाण्डस्य तत्र वीरविलासिनं नायकविशेषं हनुमन्तम् आलिलिङ्ग। इदमेव तस्य वैशिष्ट्यम्। एतादृशं सुन्दरकाण्डं वयं पठितुम् इदानीं प्रवृत्ताः स्मः। सर्वेषामपि सुन्दरकाण्डस्य पारायणे वयं शुभम् अस्माकं केन्द्रगणपक्षतः आशास्महे। भवतां सुन्दरकाण्डपारायणं नितान्तम् उज्ज्वलं भवतु। बहवः तत्त्वांशाः भवद्भिः विज्ञायन्ताम् इति वयम् आशास्महे। सर्वेभ्यः अपि सुन्दरकाण्डपठनाय किञ्च आन्तं रामायणपठनाय च वयं शुभाशयान् वितनुमः। जीयात् गीर्वाणभारती। जयतु श्रीरामचन्द्रः। नमो नमः।